हनुमद्भुजङ्गस्तोत्रम्। ॐ प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्वीपिशौर्यं तुषाराग्रिधैर्यं तृणीभूतहेतिं रणोद्यग्निभूतिं भजे वायुपुत्रं पवित्राप्रमित्तम्। भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासम्। भजे लक्ष्मणप्राणरक्षादिरक्षं भजे तोषितानेकगीर्वाणकक्ष्यं भजे घोरसङ्ग्रामसीमावताक्षं भजे राम रामेति सम्प्राप्तरक्षम्। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परीभूतसूर्याय तुभ्यं नमस्ते कृतामध्यकायाय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्त्याय तुभ्यम्। हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मध्यः पठन्नश्नतोऽन्ति प्रमुक्ता गजानः सदा सर्वदा रामभक्तिं प्रयाति। हरिः ॐ।